गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपाकटाक्षार्कज्योतिः शमितममताबन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्दृढयितुं त्वरीयं पादाब्जं सुकृतपरिपाकेन सुजनाः। जडानामप्यम्बस्मरणसमये त्वच्चरणयोर्भ्रमन्मन्धक्ष्माभृद्घुमघुमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकला विभान्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः। वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने। भवस्यैवानन्दं विदधदपि कामाक्षि चरणा भवत्यास्तद्रोहं भगवति किमेवं वितनुते। यदत्यन्तं तां यत्यलसगतिवार्ता स्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलं ते पदयुगम्। किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिसिते। मनोरङ्गे मत्के विबुधजनसम्मोदजननी परागव्यासङ्गा सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगली नर्तकवधूः। परिष्कुर्वन्मातः पशुपतिकपर्दं च विषये पराजां हृत्पद्मं परमभणितीनां च मकुटम्। परस्ते पादोऽयं परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपाथोजमहिमा।